राम राम सर्वेभ्यः क्षम्यताम्। राम राम। श्रूयते वा सम्यक् ध्यान्? आमण्ण श्रूयते। राम राम। आमण्ण श्रूयते। श्रूयते वा? आमण्ण श्रूयते। सर्वेभ्यः स्वागतं। कक्षां प्रारभ्य येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौदाकिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ द्वितीयाध्याये चतुर्थः पादः। विहान आमण्ण द्विगुरेकवचनं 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 द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् द्वन्द्वश्च प्राणितूर्यसेनाङ्गानां द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् अनुवादे चरणानाम् अनुवादे चरणानाम् अध्वर्युक्रतुरनपुंसकम् अध्वर्युक्रतुरनपुंसकम् सम्यक् न श्रुतं, पुनः वदतु। अध्वर्युक्रतुरनपुंसकम्। श्रूयते वा? आमण्ण श्रूयते। अध्वर्युक्रतुरनपुंसकम् अध्वर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम् अध्ययनतो विप्रकृष्टाख्यानाम् अध्ययनतो विप्रकृष्टाख्यानाम् जातिरप्राणिनाम् जातिरप्राणिनाम् विशिष्टलिङ्गो नदीदेशो ग्रामाः विशिष्टलिङ्गो नदीदेशो ग्रामाः विशिष्टलिङ्गो नदीदेशो ग्रामाः क्षुद्रजन्तवः क्षुद्रजन्तवः येषां च विरोधः शाश्वतिकः येषां च विरोधः शाश्वतिकः येषां च विरोधः शाश्वतिकः शूद्राणामनिरवसितानाम् गवाश्वप्रभृतीनि च गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यष्ववडवपूर्वापराधरोत्तराणाम् विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यष्ववडवपूर्वापराधरोत्तराणाम् विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यष्ववडवपूर्वापराधरोत्तराणाम् विप्रतिषिद्धं चानधिकरणवाची विप्रतिषिद्धं चानधिकरणवाचि न दधिपय आदीनि न क्षम्यताम्। दधिपय आदीनि
नदधिपय आदीनि अधिकरणैतावत्त्वे च अधिकरणैतावत्त्वे च अधिकरणैतावत्त्वे च विभाषा समीपे विभाषा समीपे विभाषा समीपे सनपुंसकम् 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 अव्ययीभावश्च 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 तत्पुरुषो कर्मधारयः तत्पुरुषोऽनं कर्मधारयः तत्पुरुषोऽनं कर्मधारयः संज्ञायाङ्कन्थोषी नरेषु संज्ञायाङ्कन्थोषी नरेषु संज्ञायाङ्कन्थोषी नरेषु उपज्ञोपक्रमन्तदात्याचिख्यातायाम् उपज्ञोपक्रमन्तदाद्याचिख्यासायाम् उपज्ञोपक्रमन्तदाद्याचिख्यासायाम् छायाबाहुल्ये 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 सभाराजा मनुष्यपूर्वा सभाराजा मनुष्यपूर्वा सभाराजा मनुष्यपूर्वा अशाला च अशाला च अशाला च विभाषा तेनासुराच्छायाशाला निशानाम् विभाषासेनासुराच्छाया विभाषासेनासुराच्छाया शाला निशानाम् विभाषासेनासुराच्छाया शाला निशानाम् परवल्लिङ्गम् द्वन्द्वतत्पुरुषयोः परवल्लिङ्गम् द्वन्द्वतत्पुरुषयोः परवल्लिङ्गम् द्वन्द्वतत्पुरुषयोः पूर्ववदश्वपडवौ पूर्ववदश्ववडवौ हेमन्तशिशिरावहोरात्रे चच्छन्दसि हेमन्तशिशिरावहोरात्रे च छन्दसि हेमन्तशिशिरावहोरात्रे च छन्दसि रात्राह्नाः पुंसि रात्राह्नाः पुंसि रात्राह्नाः पुंसि अपथन्नपुंसकम् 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 अर्धच्चाः पुंसि च अर्धर्चाः पुंसि च अर्धर्चाः पुंसि च इदमोन्वादेशेषनुदात्तस्तृतीयादौ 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 एतदस्त्रतसोऽस्त्रतसौ एतदस्त्रतसोऽस्त्रतसौ चानुदात्तौ एतदस्त्रतसोऽस्त्रतसौ चानुदात्तौ द्वितीयाटौ स्वेनः द्वितीयाटौ स्वेनः आर्धधातुके आर्धधातुके अधो जग्धिर्ल्यप्तिकिति अधो जग्धिर्ल्यप्तिकिति लुङ्सनोर्घसृ लुङ्सनोर्घसृ घञपोश्च खञपोश्च बहुलं छन्दसि बहुलं छन्दसि लिट्यन्यतरस्याम् लिट्यन्यतरस्याम्
वेञो वयिः वेञो वयिः वेञो वयिः हनो वधलिङि हनो वधलिङि हनो वधलिङि धन्यवादाः अभ्यां स्नेहः अस्ति वा आमस्मि महोदय। लुङि च लुङि च आत्मनेपदेष्वन्यतरस्याम् आत्मनेपदेष्वन्यतरस्याम् इणो गालुङि इणो गालुङि नौगमिरबोधने नौगमिरबोधने सनि च सनि च इङश्च इङश्च गाङ्लिटि गाङ्लिटि विभाषालुङृङोः विभाषालुङृङोः नौ च संष्टङोः नौ च संश्चङोः हस्तेर्भूः अस्तेर्भूः ब्रुवो वचिः ब्रुवो वचिः चक्षिणः ख्याङ् चक्षिणः ख्याङ् वालिटि वालिटि अजेर्व्यघञपोः अजेर्व्यघञपोः वायौ वायौ न्यक्षत्रियार्षङितो यूनिलुगणिनोः न्यक्षत्रियार्षनितो यूनिलुगणिनोः पैलादिभ्यश्च पैलादिभ्यश्च इञः प्राचाम् इञः प्राचाम् न तौल्बलिभ्यः न तौल्वलिभ्यः तद्राजस्य बहुषु तेनैवास्त्रियाम् तद्राजस्य बहुषु तेनैवास्त्रियाम् यस्कादिभ्यो गोत्रे यस्कादिभ्यो गोत्रे यञयोश्च यञ्यञोश्च अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरोभ्यश्च अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरोभ्यश्च बह्व च इञः प्राच्यभरतेषु बह्व च इनः प्राच्यभरतेषु न गोपवनादिभ्यः न गोपवनादिभ्यः तिककितवादिभ्यो द्वन्द्वे तिककितवादिभ्यो द्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिनच आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिनच सुपोधातु प्रातिपदिकयोः
सुपो धातु प्रातिपदिकयोः सुपो धातु प्रातिपदिकयोः अधिप्रभृतिभ्यः शपः अधिप्रभृतिभ्यः शपः अधिप्रभृतिभ्यः शपः बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि यङोचि च यङोचि च यङोचि च जुहोत्यादिभ्यः श्लुः जुहोत्यादिभ्यः श्लुः जुहोत्यादिभ्यः श्लुः बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि गातिस्थाघुपा भूभ्यः सिचः परस्मैपदेषु गातिस्था गुपा भूभ्यः सिचः परस्मैपदेषु गातिस्था गुपा भूभ्यः सिचः परस्मैपदेषु विभाषाघ्राधेक्षाच्छासः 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 तनादिभ्यस्तथातोः तनादिभ्यस्तथासोः तनादिभ्यस्तथासोः मन्त्रे घसह्वरनशवृदः वृच्छृगमिजनिभ्यो लेः मन्त्रे घसः वर्णशवृदः दृक्ष्कृगमिजनिभ्यो लेः मन्त्रे घसः वर्णशवृदः दृक्ष्कृगमिजनिभ्यो लेः आमः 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 अव्ययादापुपः अव्ययादाप्सुपः अव्ययादाप्सुपः नाव्ययीभावादतोऽम्त्वपञ्चम्याः नाव्ययीभावादतों त्वपञ्चम्याः नाव्ययीभावादतों त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलम् तृतीया सप्तम्योर्बहुलम् तृतीया सप्तम्योर्बहुलम् लुटः प्रथमस्य डारौ रसः लुटः प्रथमस्य डारौ रसः लुटः प्रथमस्य डारौ रसः द्विगुरुपत्न्योपक्रमौ वेण्यो वयर्नतौल्बलिभ्य आमः पञ्च द्विगुरुपज्ञोपक्रमं वेण्यो वैर्नतौल्वलिभ्य आमः पञ्च द्विगुरुपज्ञोपक्रमं वेण्यो वैर्नतौल्वलिभ्य आमः पञ्च इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः धन्यवादाः स्नेहः अधुना चतुर्थपादस्य अभ्यासं कुर्मः Now we will practice the fourth pada. Those who have memorized, kindly raise your hand. Arun Kumar Mahodaya. Arun Kumar Mahodaya. Mahodaya, aham just 41 sutras I have memorized. Okay. You can start. You can. Mahodaya. अथ पाणिनीयसूत्रपाठे द्वितीयाध्यायस्य चतुर्थः पादः द्विगुरेकवचनं द्वन्द्वश्च प्राणितुर्यसेनाङ्गानाम् अनुवादे चरणानाम् अध्वर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम् जातिरप्राणिनां विशिष्टलिंगो नदी देशो ग्रामाः शूद्रजन्तवः येषां च विरोध शाश्वतिकः शूद्राणामनिरवसितानां
शूद्राणाम् अनिरवसितानां 11th sutra is शूद्राणाम् अनिरवसितानां महोदय 11th गवाश्व गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुशकुन्यश्ववडवपूर्वपरादरोत्तराणां विप्रतिषिद्धं चानधिकरणवाची न दधिपय पूर्वापरो the पूर्वापरादरोत्तराणां tell the whole sutra again. Vibhasha विभाषा वृक्षमृह तृणधान्यव्यञ्जनपशु पशुशकुन्यश्ववडव पूर्वापराधरोत्तराणां विप्रतिषिद्धं चानधिकरणवाची न दधिपयादीनि विभाषा न दधिपयादीनि अधिकरणैतावत्वे च विभाषा समीपे स नपुंसकम् अव्ययीभावश्च तत्पुरुषो नञ्च कर्मधारयः Then the 20th sutra is तत्पुरुषो नञ्च कर्मधारयः संज्ञायां खन्दोषी नरेषु. Shall I continue, Mahadev? Continue. 21st is, why am I forgetting? उपज्ञोपक्रमं तद्याद्याचिक्यासायां छायाबाहुल्ये सभा राजा मनुष्यपूर्वा अशाला च विभाषा सेनासुरा छायाशाला निशानां परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः पूर्ववदश्ववडवौ हेमंत शिशिरावहो रात्रे च छन्दसि रात्रान् हाहाः पुंसि. So much of break. रात्रान् हाहाः पुंसि अपथन्नपुंसकम् अर्धश्चाः पुंसि च इदमोन्वादेशे असनुदात्तस्तृतीयादौ एतदस्त्रतसौ चानुदात्तौ द्वितीयाट्टौ स्वेनः आर्धधातुके अधो जग्धिर्ल्यप्तिकिति लुङ्सनो गस्ल घञपोश्च बहुलञ्छन्दसि लिट्यन्यतरस्यां मेञो वैः. 41 41 किल वेञो वैः is 41. तावदेव कण्ठस्थी खलु. आम् महोदय. अस्तु, धन्यवादः. आम् महोदय. राघवेन्द्र महोदय. राम श्रूयते वा? राम श्रूयते. ओके, फ्रॉम 41. वेयो वैः हनो वदलिङि लुङि च आत्मनेपदेष्वन्यतरस्याम् इणोगा लुङि नौगमिरबोधने सनि च इङश्च गाङ्लिटि विभाषा लृङ्गोः नौ च संश्चङोः अस्तेर्भूः भ्रुवो वचिः चक्षिङख्यां वालिटि अजेर्व्यघयपोः वायौ नक्षत्रियार्षैत यूनिलुगणियोः पैलादिभ्यश्च इयः प्राचां नतौल्वलिभ्यः तद्राजस्य
बहुषु तेनैवा स्त्रियां यस्कादिभ्यो गोत्रे यययोश्च अत्रिभृगुकुत्सवसिष्ठगोतमाङ्गिरोभ्यश्च बह्वच इयः प्राच्य भरतेषु न गोपवनादिभ्यः टीकाकितवादिभ्यो द्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे आगत्य कौण्डिन्ययोरगस्तिकुण्डिन च सुपोधा पुनः वदन्तु महोदय। आगत्य आगस्त्य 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 कौण्डिन्ययोरगस्तिकुण्डिन च सुपोधातु प्रातिपदिकयोः अधिप्रभृतिभ्यः शपः बहुलं छन्दसि यङोचि च जुहोत्यादिभ्यः श्लुः बहुलं छन्दसि गातिस्था घुफा भूभ्यसि च परस्मैपदेषु विभाषा घ्राधेच्छाच्छासः तनादिभ्यस्तथासोः मन्त्रे घसह्वरणशवृदहात् वृच्कृगमिजनिभ्यो लेः आमः अव्ययादात् सुपः नाव्ययी भावादतों त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलं लुटः प्रथमस्य डारौ रसः द्विगुरुपज्ञोपक्रमं वेयो वैर्नतौल्वलिभ्यः आमः पञ्च इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः। उत्तमं, सम्यक् उत्तमं। धन्यवादः। Anyone else? Raghavendra Modi, you have memorized the complete pada. Yes, complete. धन्यवाद। Next, anyone else who would like to chant? Those who have memorized, raise your hand. Cannot raise, then we will go to the chanters. Okay, no one else has memorized, I guess. We will. Okay, Chitra Bhagini, have you memorized? No, Mahadaya, only chanting. Okay, then just one second. Anyone who has started memorizing and has done 20 sutras, kindly raise your hand. Anyone? Okay, no one has memorized. Okay. Okay, we will do the Pathanabhyasa, Chitra Bhagini. अस्तु महोदय। द्विगुरेकवचनं द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् अनुवादे चरणानाम् अध्वर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम् जातिरप्राणिनाम् विशिष्टलिङ्गो नदीदेशो ग्रामाः क्षुद्रजन्तवः येषाम् च विरोधः शाश्वतिकः शूद्राणामनिरवसितानाम् गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्य वडव पूर्वा। Chitra Bhagini, you are not audible. Oh, I think she got disconnected. Okay. Ramakrishna Shastri Mahodaya. नमस्कार महोदय। श्रूयते वा? श्रूयते। विभाषा वृक्षमृगतृणधान्यव्यञ्जन पशुशकुन्यस्व वडवपूर्वापराधरोत्तराणाम् विप्रतिषिद्धं चानाधिकरणवाची न दधिपय आदीनि अधिकरणैतावत्त्वे च विभाषा समीपे सनपुंसकम् अव्ययीभावश्च तत्पुरुषोऽनं कर्मधारयः संज्ञायां कन्थोऽसि नरेषु
उपज्ञोपक्रमं तदाद्याचिख्यासायां छाया बाहुल्ये सभाराजा मनुष्यपूर्वा अशाला च विभाषा सेनासुराच्छायाशालानिशानाम् परवल्लिङ्गन्द्वन्द्वतत्पुरुषयोः पूर्वपदश्ववडवौ हेमन्तशिशिरावहोरात्रे च छन्दसि रात्राह्नाहाः पुंसि अपथं नपुंसकम् अर्धर्चाः पुंसि च इदमोन्वादेशेषनुदात्यादौ एतदस्त्रतसौ चानुदात्तौ एतदस्त्रतसोऽस्त्रतसौ चानुदात्तौ द्वितीयाटौ स्वेनः अर्धधातुके अदोजग्धिर्ल्यप्तिकिति लुङ्सिनोर्घस्लु घञपोश्च बहुलञ्छन्दसि लित्यन्यतरस्यां वेञो वयिः हनोवधलिङि लुङि च आराम धन्यवादः महोदय सम्यक् उक्तम् चित्रा भगिनी आर् यु बैक् Yes, Mahodaya. Suddenly I was kicked out of this thing. I was not able to log in. So where are we? from 41 you can continue. Okay, say 41. Veyo vaihi anovadalini lungi cha atmane padeshvanyatarasya inogalungi naugamirabodhane sanicha ingasha gangliti vibhashalunglungoho naucha samschangoho asterbuhu bruvo vachihi chakshinga kyang चक्षिङ् वालिति अजेर्व्यगञपोः वायौ न्यक्षत्रियार्षज्ञितो योनि लुगनिञोः पैलादिभ्यश्च इञः प्राचां न तौल्बलिभ्यः तद्राजस्य बहुषु तेनैवास्त्रियां यस्कादिभ्यो गोत्रे यञ्योश्च अत्रिभृगकुत् धन्यवाद. Or would you like to finish the pada? Yes, Mahodaya. Okay, you can continue. अत्रिभृगुकुत्सवसिष्ठगोत्तमाङ्गिरोभ्यश्च बह्व्यच इनः प्राच्य भरतेषु न गोपवनादिभ्यः तिककितवादिभ्यो द्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिन च सुपोदातु प्रातिपदिकयोः अधिप्रभृतिभ्यः शपः बहुलञ्छन्दसि यङोचि च जुहोत्यादिभ्यः श्लुः बहुलञ्छन्दसि गातिस्तागुपाभूभ्यः सिचः परस्मैपदेषु विभाषाग्राधेच्छाच्छासः तनादिभ्यस्तथासोः मन्त्रे वृदहात्वृच्छृगमि जनिभ्यो लेहे आमः अव्ययादाप्सुपः नाव्ययीभावादतोत्म तत् नागतम् नाव्ययीभावादतोऽन्त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलम् लुटः प्रथमस्य डारौ रसः द्विगुरुपज्ञोपक्रमं वेयो वैर्नतौल्बलिभ्य आमः पञ्च इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः. धन्यवादः महोदय. Anyone else who would like to join?
ये पठनं कर्तुम् इच्छन्ति कृपया हस्तमुन्नयन्तु। श्रीकुमारी, नमस्ते महोदय। नमस्कारः। You can start from the beginning. ओके महोदय। द्विगुरेकवचनं द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् अनुवादे चरणानाम् अध्वर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम्. Please move the screen upwards, sir. Sir, could you please move screen upwards? It is seen It's not visible here. now. Jati. Now only 2 lines. I can see only 2 more lines. That's all. Then how have you logged in? Have you logged in mobile or computer? Laptop only. Then I think there's some setting issue. Okay, then There are at least 8 sutras visible on the screen. okay, sir. Then I Just will check. start looking into that website, Ashtadhyayi website. From there I can. Or else you can see here, it's okay. But Okay, for starting the from next there. time, you can just check. Okay. Okay. Anuvade charananam अर्ध्वयुक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम् जातिरप्राणिनां विशिष्टलिङ्गो नदीदेशो ग्रामाः क्षुद्रजन्तवः येषाञ्च विरोधः शाश्वतिकः शूद्राणामनिरवसितानां गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्यव्यञ्जनपशुश्चकुन्यश्व वटवपूर्वापराधरोत्तराणां विप्रतिषिद्धञ्चानधिकरणवाचि न दधिपय आदीनि अधिकरणैतावत्त्वे च विभाषा समीपे न नपुंसकम् अव्ययीभावश्च तत्पुरुषो न कर्मधारयः संज्ञायाङ्कन्धोषीनरेषु उपज्ञोपक्रमन्तदाद्याचिध्यासायां छाया बाहुल्ये सभाराजा मनुष्यपूर्वा अशाला च विभाषा सेनासुराझाया शाला निशानां परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः पूर्ववदश्ववटवौ हेमन्दशिशिरावहोरात्रे च छन्दसि रात्रान् पुंसि अपधं नपुंसकम् अर्थर्चाः पुंसि च इदमोन्वादेशेषनुदात्तस्तृतीयादौ एतदस्त्रतसोऽस्त्रतसौ चानुदात्तौ द्वितीयाटौ स्वेनः आर्धधातुके अदो जग्धिर्लिप्तिकिति लुङ्सनोर्घस्लु घञपोश्च बहुलं छन्दसि लिट्यन्यतरस्यां वेण्यो वैः हनो। धन्यवादः भगिनि, धन्यवादः। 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 अग्रिमम् अग्रे यः कोऽपि वक्तुमिच्छति चेत् कृपया हस्तमुन्नयन्तु। गीर्वाणी भगिनी।
नमस्कारः वयो वैः हनो वधलिनि वेयो वचिः वेयो वैः हनो वधलिनि लुङि च आत्मनेपदेष्वन्यतरस्यां इणोगालुङि नौगमिरबोधने सनि च इङश्च ङाङ्लिटि विभाषा लुङोः नौ च सञ्चणोः अस्तेर्भूः भ्रुवो वचिः चक्षिण्यः ख्यायाय एकवारं पुनः वदतु महोदय चक्षिण्यः ख्याय आं सम्यक् दक्षिणः ख्याङ् चक्षिण्यः ख्याय वालिति अजेर्व्यर्घयपोः वायौ न्यक्षत्रियार्ष नितो योनि लिङ्गिनोः पैलादिभ्यश्च नियः प्राचां न तौल्वालिभ्यः तद्राजस्य बहुषु तेनैवा स्त्रियां यस्कादिभ्यो गोत्रे ययोश्च अत्रिभृगु कृत्स वसिष्ठ गौतमाङ्गीरसोभ्यश्च बह्वचः गौतमाङ्गिरोभ्यश्च अत्रिभृगु कुत्स वसिष्ठ गौतमाङ्गीरोभ्यश्च बह्वचः इयः प्राच्य भरतेषु न गोपवनादिभ्यः तिककितवादिभ्यो द्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे अगस्त्य कौण्डिन्ययोरगस्तिकुण्डिन्यन च सुपोधातु पुनः वदामि आगस्त्य कौण्डिन्ययोरगस्तिकुण्डिनन च आगस्त्य कौण्डिन्ययोरगस्तिकुण्डिनच सुपोधातु प्रातिपदिकयोः अधिप्रभृतिभ्यः शपः बहुलं छन्दसि ययोचि च जुहोत्यादिभ्यः श्लुः बहुलं छन्दसि गातिस्थाघुपाभ्यूभ्यः सिचः परस्मैपदेषु विभाषाघ्नाधेच्छाश्च विभाषाघ्राधेच्छासा एकवारं वदतु महोदय एतत् विभाषाघ्राधेच्छाच्छासः शाच्छासः विभाषाघ्राधेच्छाच्छासः तनादिभ्यस्तभ्यासोः मन्त्रे ग्रहस्वरणश मन्त्रे ग्रसस्वरणश मन्त्रे ग्रसस्वरण ग्रसह्वरण सम्यक् वा मन्त्रे घसवर्ण श्रुवृद
मंत्रे घसः पर्णशवृत दहाधृक्षुक् गमि गमिजनिभ्यो लेः आमः अव्ययादाप्सुपः नाव्ययीभावादतो मत्वपञ्चम्याः तृतीया सप्तम्यो बहुलं लुटः प्रथमस्य डारौ रसः द्विगुरुपज्ञोपक्रमं मयो मेयो वैर्नतौल्वलिभ्य आमः पञ्च इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थपादः। उत्तमं, सम्यक् उक्तम्। इतोपि किञ्चित् अभ्यासः अपेक्षितः। सम्यक् उक्तं, धन्यवादाः। Anyone else who would like to kindly raise Nagashri Bhagini? Okay. Girija Krishnamurthy. राम राम नमस्कारः। द्विगुरेकवदनं द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् अनुवादे चरणानाम् अर्धर्युक्रतुरनपुंसकम् अध्ययनतो विप्रकृष्टाख्यानाम् जातिरप्राणिनाम् विशिष्टलिङ्गो नदीदेशो ग्रामः क्षुद्रजन्तवः येषां च विरोधश्चाश्वतिकः शूद्राणामनिरवसितानां गवाश्वप्रभृतीनि च विभाषा वृक्षमृगतृणधान्यव्यञ्जन शकुन्यस्व वडव पूर्वापराधरोत्तराणां विप्रतिषिद्धं चानधिकरणभाषी नदधिपय आदीनि अधिकरणैतावत्त्वे च विभाषा समीपे तनपुंसकम्। अव्ययीभावश्च तत्पुरुषोऽनञ् कर्मधा संज्ञायां सन्तोषीनरेषु उपज्ञोपक्रमं एकवारं वदतु भवान्। उपज्ञोपक्रमं तदाद्यातिख्यासायाम् तदाद्याचिख्यासायां छाया बाहुल्ये सभा राजा अशाला च विभाषा सेनासुराच्छायाशालानि चाला परवल्लिङ्गं तत्पुरुषयोः पूर्ववदस्व वडवौ हेमन्त शिशिरावहो रात्रे च छन्दसि रात्राह्नाः पुंसि अपथन्नपुंसकम् अर्धर्चाः पुंसि च इदमोन्वादेशेषनुदात्तस्तृतीयादौ एतदस्त्रतसौ च अनुदात्तौ द्वितीयाटौ स्वेनः आर्धधातुके अधोजग्धिर्ल्यप्ति इति वक्तव्यं वा? ल्यप्ति अधोजग्धिर्ल्यप्तिकिति घसल करेक्ट समीचीनं वा? घसल it is not r lala lili lulul r नास्ति घस्र घान्यापो घसल
Agast, Lip. lung sanorghasl, घञपोश्च बहुलं Hmm. छन्दसि लिट्यन्यतरस्यां वेयो वैः अनोवधलिङि लुङि च आत्मनेपदेष्वन्यतरस्यां विणोगालुङि नौगमिरपोधने सनि च इडश्च गाङ्गिति Ingascha. इङश्च इडव Nga. Danas. Nga. इंगश्च गांग लिटि विभाषा लुङ् नौ च संज्ञोः Samschangoh. संज्ञोः Samschangoh. संचङोः नव Samschangoh. संचङोः समीचीनं वा अस्ते Alam mode. धन्यवादः समयं last 35 sutras. Anyone wishes to chant, kindly raise your hand. Geeta Kishore. Agraja, I have a doubt actually. Now we have this. How to? I get confused with like 54. There is one Chang Ching. That third letter of the first word and the last letter of the second word. How to pronounce? How to differentiate the pronunciation? But how to differentiate between what? Means there is a d and dot, right? How to pronounce that letter? Chakshi. Chakshinga. Chakshinga. Chang. We should touch our upper palate by the tongue. No, this is kantya. The lip, the tongue shouldn't move at all. That is, the front portion of the tongue will not move. It is just the kantha. Chakshinga. Chang. Kantastha. Okay. Ka, kha, ga, kha, nga, nga. Okay. And kyang. Kyang. So there, your we call it as Jihva Upagram. The penultimate part of the tongue should touch the palate. Chakshinga, kyang, nya, nya, cha, cha, ja, ja, nya. And it should touch completely. Kyang. So some people tell kyang. It is not kyang. It is kyang. It should touch. Tongue should touch. Okay. Dhanyawad. Dhanyawad. Would you like to chant, Bhagini? This I am not well versed. Okay. Kamyata. No problem. Anyone else? Anyone else who would like to chant last 35 sutras? Akila Bhagini. Namaste Mahodaya. Namaskara. Nau cha samschangoho aster bhuhu Bruvo vachihi chakshing akhyanya valiti ajervyaghanyapoho vayau nyakshatriyarshanyito yuni luganiyoho पैडादिभ्यश्च इञः प्राचां न तौल्वालिभ्यः तद्राजस्य बहुषु तेनैवास्त्रियां यस्कादिभ्यो गोत्रे यञयोश्च अत्रिभृगुकुत्सवसिष्ठ गोतमाङ्गि अत्रिभृगुकुत्सवसिष्ठ गोतमाङ्गिरोभ्यश्च बह्वच इञः प्राच्य भरतेषु नगोपवनादिभ्यः तिककितवादिभ्यो द्वन्द्वे उपकादिभ्योऽन्यतरस्यामद्वन्द्वे आगस्त्यकौण्डिन्ययोरगस्तिकुण्डिन च सुपोधातु प्रातिपदिकयोः
आदिप्रभृतिभ्यः शपः बहुलं छन्दसि यङोचि च जुहोत्यादिभ्यः श्लुः बहुलं छन्दसि गातिस्था गुपा भूभ्यः सिचः परस्मैपदेषु विभाषाघ्राधेक्षाच्छासः तनादिभ्यस्तथासोः मन्त्रे घसः वरणश वृच्छकृगमिजनिभ्योलेः आमः अव्ययादाप्सुपः नाव्ययी भावादतों त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलं लुटः प्रथमस्य डारौ रसः लुटः प्रथमस्य डारौ रसः द्विगुरुपज्ञोपक्रमं वेयो वयिर् नतौल्वलिभ्य आमः पञ्च इति पाणिनीयसूत्रपाठे द्वितीयाध्याये चतुर्थः पादः। धन्यवादः। धन्यवादः। Last one announcement. We'll close the session with this. One announcement to be made. We'll have the assessment in the next month. We'll tell the date as soon as possible. We will just send a survey, that is poll in WhatsApp. So those who are willing to opt for memorizing, you can opt for memorizing. Those who are willing for chanting the Parayana, you can opt for the Parayana. So we'll be sending that poll, and based on the numbers, we'll be telling the exact date by the next week. So kindly start memorizing properly. Once महोदय we are ready. महोदय अहं वाट्सप् कने न अस्मि महोदय कृपया Just if you're not there in the WhatsApp group, just send a mail to sanskritfromhome@vimala.in. We will add you. That is, we will send you the link. धन्यवाद. Agraja, now if initially if we opt for only Parayana, then we'll get next a chance to memorize also. That is, again, we'll not have the assessment. You can memorize on your own, but this is the final assessment. Okay. Later on, we'll move on to the next course, that is 7, 8 chapters, and 3, 4, 5, 6. Like this, we'll move on. You will not get a chance to again give the memorizing assessment for these 2 chapters. For the next chapters, if you want, you can memorize. Okay. But this is the only one and only assessment. So there will be no repetition of the assessment. So Okay. kindly, you will get ample time. From now, you will get at least 1 month time. So maybe tentatively we can have the second week of March. Yeah. As that earlier the exam. shared, no, Agraja. Sorry? As a good friend, I am unable to recall or retain the older this thing. So that's the reason. No worries. And I am Mail trying ID, what is the mail ID? Sanskritfromhome@vyomalabs.in. Okay. धन्यवाद. Geeta, when you're telling. Yeah, that's like last week I was just sharing my experience, like I am unable to recall. So that's the reason. But I will definitely try. And I am following what you said, Agraja, like to see and read. That is little bit effective, I feel. I'm doing twice a day as of now. So let me try. Dhanyavad. But that is not an immediate solution. That also I will tell. For next 1 month, that will not be a solution for you to memorize. So for memorizing for the next 1 month, you need to give time, the sample time, and directly memorize. Start memorizing. That is, take 40 Sutra chunks and start Bhayatic Dhamma or 2020 and start memorizing them. Close the book, memorize, recall. If you are unable to recall, again refer the book, again recall. Like this you need to do. The method I told is for long-term memory. For short-term, this will work. That is just memorizing those 20 sutras like that you can memorize. But
there is a catch for that. You will not be able to tell the other pada effectively. That is, if there are repeated words in each pada, you will get confusion. Say in this pada only, we have Bahulan Chandasya occurring 3 times. So And Dvandva in are such like cases, that. it will be difficult. Yes, yes. Sure. But for that, whatever method I told, at least you need to practice that for 6 or 8 months. Only then Okay. you will see the effect of that. Till then, it is not. You may see a little effect here and there, but the actual fruit will be experienced only after 6 or 8 months. Okay, got it. For assessment, it would be Prathama and Dvitiya. Yes, yes. First and Okay. second chapter both together. Okay, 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 So this will be the final assessment. okay. Dhanyavada, Guruji. Mahodaya, to participate in a memorization test, all 8 padas should be compulsorily memorized, is it? Correct. There is no option of memorizing one. I will just ask, confirm with sir, but if I memorize one adhyaya, the second adhyaya is very easy. Yeah. I would prefer you, I would request you to memorize, that is, give the memorization for both. I think almost If I have have already done. memorized. You can take a call, but I will, if you want to give memory part memorization, memory test for one adhyaya, another adhyaya to give Parayanam. Mostly it is not allowed. I will anyhow confirm with sir. Any other question? There is one question. Please repeat the date. So the date, exact date, we will decide based on the numbers. But for now, the tentative dates are the second week of March. Second week of March would be the assessment tentatively, but exact date will come once we get the number. So first we will send a poll. You can answer the poll. Based on that, we will announce the date. Anything else? Any other question or any doubt? We will end today's session here. Sarvebhyah dhanyawad. Akhila Bhagini, did you have any question? No, Mahodaya, it's answered. Okay. Then dhanyawadaha. Sarvebhyah dhanyawadaha. We will meet in the next class. Lokas samastas sukhino bhavantu. Sarvebhyah dhanyawadaha.